व्याजेन श्रीशैलेशदयापात्रं धीभक्त्यादिगुणार्णवं यतीन्द्रप्रवणं वन्दे रम्यजावातरं मुनिं यो नित्यमच्युतपदाम्बुजयुग्मरुक्मं व्यामोहतः तदितराणि तृणाय मेने अस्मद्गुरोः भगवतोऽस्य दयैकसिन्धोः रामानुजस्य चरणौ शरणं प्रपद्ये। श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। स्वधर्म ॐ यत्पदाम्भोरुहध्यानविध्वस्ताशेषकल्मषः वस्तुतामुपयातोऽहं यामुनेयन्नमामि तम्। श्रीमद्गीताभाष्ये प्रथमाध्यायः। तत्र प्रथमश्लोकस्य अवतारिकाभागः एव। तात्पर्यचन्द्रिकया सह अवलोकनावसरे तत्रत्य भूभारावतरणव्याजेन दिव्यचेष्टितानि कुर्वन् इत्यादि भाष्यवाक्यं यद्वर्तते तत्र पाण्डुतनययुद्धप्रोत्साहनव्याजेन इत्याकारकं विशेषणम् आलोकनीयम्। एवं प्राचीनभगवच्चरितस्य श्रीमद्गीतार्थोपदेशेन संगतिः प्रदर्शिता। गीतार्थोपदेशेन सह प्राचीनभगवच्चरितस्य भगवतः श्रीकृष्णस्य यत् चरितं नाम तदीय पूतनाशकटयमलार्जुनादीनां संहारः एवं एतेषां परमभागवतानाम् अनुग्रहः तदुभयमपि अत्र चरितम् अनेन गीतार्थोपदेशेन संगच्छते इति उपदर्शितम्। यतोहि अवतीर्य खलु सः गीताशास्त्रम् उपदिशति। साक्षात् श्रीकृष्णः अवतरणम् एतन्मुख्योद्देशेन भक्तानाम् अनुग्रहार्थं तेषां साक्षात् आश्रयणं भवतु इति दृष्ट्या अवतीर्य साधूनां परिरक्षणम् अकरोत्। तद्व्याजेन दुष्टानां शिक्षणमपि अकरोत्। नाम दुष्टशिक्षण शिष्टपरिरक्षण पुरस्सरं साधुपरित्राणार्थम् अवतीर्णः स भगवान् पुरुषोत्तमः श्रीकृष्णः गीतोपदेशमकरोत्। आश्रयणं कथं कर्तव्यम्? एतदुपदेशमार्गेण भगवदाश्रयणक्रमम् एते साधवः सर्वेपि भक्ताः जानीयुः। अतः उपदेशमकरोत्। तदपि युद्धप्रोत्साहनव्याजेन अकरोत्। उपदेशे व्याजः युद्धप्रोत्साहनम्, अवतरणे व्याजः कः इति चेत् तदानीं तत् उपदर्शितं तत्र। अतः इदानीं तेन गीतार्थोपदेशेन सह तदीयचरितस्य संगतिमपि प्रदर्श्य इदानीं वक्ति पाण्डुतनययुद्धप्रोत्साहनव्याजेन इति भारतकथासंगतिः। श्रीमन्महाभारतस्य कथासंगतिः। कथायां
युद्धक्षेत्रे यः पाण्डुतनयः अर्जुनः युद्धं कर्तुम् अनुत्साहं प्रादर्शयत् तत्कृते उत्साहवर्धनव्याजेन इति दर्शयति। अत्र व्याजशब्देन स्थानस्नेहकारुण्यधर्माधर्मधिया पार्थं प्रपन्नमुद्दिश्य शास्त्रावतरणं कृतम् इत्यत्र उद्दिश्य इति पदस्य अभिप्रायो विवृतः। व्याजेन उद्देशेन प्रोत्साहनोद्देशेन शास्त्रावतरणं कृतम्। कमुद्दिश्य? प्रपन्नमुद्दिश्य, पार्थमुद्दिश्य। सः धिया आकुलितः आसीत्। आसमन्तात् पूर्णरूपेण व्याकुलचित्तः आसीत्। तत्र कारणं स्नेहः, कारुण्यं, करुणा। तदपि स्थाने कारुण्यं, स्थाने स्नेहः नासीत्। अस्थाने, अयोग्ये स्नेहः, अयोग्ये कारुण्यं। तदाधारेण धर्माधर्मधी या वर्तते तस्मिन् बुद्धौ, तस्यां बुद्धौ आकुलता आगता। किं मया युद्धमनुष्ठेयम् उत न इति सन्देहः समुत्पन्नः। अतः तादृशसन्देहपरिहाराय तत्कृते युद्धे प्रोत्साहनं भवेदिति धिया, यद्यपि सः आकुलचित्तः अतः साक्षात् उपदेशम् अकरोत् इति तु न, आकुलितः अपि प्रपदनशीलः यावता न भवति तावता परमपुरुषः मार्गदर्शनं न करोति। अतः दर्शयति पार्थं प्रपन्नमुद्दिश्य, भवन्तं विना अन्यः मार्गः मत्कृते नास्ति, अहं सर्वस्वं भवच्चरणनलिनयोः सन्निधौ समर्पणमकरवम् इति पूर्णरूपेण समर्पितचित्तः यावता न भवति तावता परमपुरुषः अपि मार्गदर्शनं न करोति। अतः प्रपन्नं पार्थम् उद्दिश्य इदं शास्त्रावतरणं कृतम् इति। प्रपन्नमुद्दिश्य इत्यस्ति खलु, तदेव व्याजशब्देन उच्यते। उद्दिश्य, व्याजीकृत्य, तदेव उद्देशः। प्रपत्तिः एव उद्देशः। प्रपत्तिर्भवति चेत् अनन्तरं सर्वं भवति। अतः प्रपत्तिमुद्दिश्य, उद्दिश्य व्याजेन पाण्डुतनययुद्धप्रोत्साहनव्याजेन किमकरोत्? ज्ञानकर्मानुगृहीतं भक्तियोगम् अवतारयामास। तत्किमर्थं? मोक्षसाधनाय। कोऽयं मोक्षः? परमपुरुषार्थलक्षणमोक्षः। परमपुरुषार्थः इत्यादिना शास्त्रस्य परमप्रयोजनं प्रयोजनाभिधानम् अस्य गीताशास्त्रस्य परमं प्रयोजनं किमिति चेत् परमपुरुषार्थलक्षणमोक्षः। यतोहि उद्देशः दर्शितः। कोऽयमुद्देशः इति चेत् पाण्डुतनययुद्धप्रोत्साहनं। तर्हि युद्धप्रोत्साहार्थमेव गीताशास्त्रम् आगतम् इति भवति चेत् तदानीं तत्रत्य मुख्योद्देशः अवधारितो न भवति।
अतः दर्शयति इदं शास्त्रं परमपुरुषार्थलक्षणमोक्षः यो वर्तते तत्साधनरूपमिदं शास्त्रम्। अतः शास्त्रस्यास्य परमं प्रयोजनं तु मोक्षः। योऽयं मोक्षः परमपुरुषार्थः इत्येवं रूपेण निश्चितः। धर्मार्थकाममोक्षाणां मध्ये अयं परमः पुरुषार्थः। तादृशस्य तस्य साधनरूपेण भवति इदं गीताशास्त्रम्। युद्धप्रोत्साहनार्थम् उपदिश्यमानं गीताशास्त्रं मोक्षाय कल्पते। अत एव अध्यात्मक्षेत्रे विद्यमानानां भारतीयानां सर्वेषां कृते प्रत्येका प्रवृत्तिः मोक्षेण सह सम्बद्धा भवेत्। मोक्षसम्बद्धा एव प्रवृत्तिः सर्वत्रापि आबालगोपालेष्वपि सर्वत्रापि बोभवीति इति तु एषा संस्कृतिः। अतः मुख्योद्देशं कथमपि विशृङ्खलितं न भवेत्। तदाधारेण एतद् गीताशास्त्रं यद्यपि युद्धप्रोत्साहनार्थम् उपदिश्यमानं परन्तु तस्य परमं प्रयोजनं तु मोक्षः। अतः मोक्षसाधनतया इदं गीताशास्त्रं किं तत् भक्तियोगरूपं गीताशास्त्रं। यद्यपि तत्र ज्ञानयोगः कर्मयोगः अपि वर्तते परन्तु ज्ञानयोग-कर्मयोग अनुगृहीतः भक्तियोगः। अतः सः भक्तियोगः एव प्रधानः। भक्तियोग अङ्गरूपेण ज्ञानयोग-कर्मयोगयोः। अतः एताभ्यां द्वाभ्याम् अङ्गीभूतः भक्तियोगः अत्र उपदिश्यमानः भवति। यश्च भक्तियोगः मोक्षसाधनतया विहितः। अतः अस्य मुख्यविषयः कः इति चेत् भक्तियोगः। तेन अत्र परमपुरुषार्थमोक्षः उक्तः इत्यनेन भूमविद्यायाम् इव आत्मानुभवोक्तिः अपि ऐश्वर्योक्तिवत् भगवदनुभवापेक्षया निकृष्टपुरुषार्थत्वज्ञापनाय सूचितम्। भूमविद्यायामिव यथा भूमविद्यायाम् आत्मानुभवः प्रधानः भवति। भूमा सम्प्रसादादध्युपदेशात्। सम्प्रसादापेक्षयापि जीवापेक्षयापि अत्यन्तम् आधिक्यरूपेण विशिष्टरूपेण उत्कृष्टरूपेण परमपुरुषः एव अभिहितः। अतः स्वात्मतत्त्वज्ञानं नास्ति इति न, परन्तु स्वात्मतत्त्वज्ञानमपि परमार्थतत्त्वज्ञानप्रयोजकमेव भवति। अतः तदेव मुख्यं। यथा आत्मतत्त्वज्ञानाय स्वात्मतत्त्वज्ञानम् इत्याकारकम् अङ्गभूतं भवति तथा भक्तियोगार्थं मोक्षार्थं ज्ञानयोगकर्मयोगयोः अपि साधनरूपत्वम्। अतः अयं भक्तियोगः एताभ्यां द्वाभ्याम् अनुगृहीतः भवति। अतः ज्ञानयोगस्य पृथक् साधनत्वं कर्मयोगस्य पृथक् साधनत्वम् इत्येवं रूपेण ये परं प्रतिवादिनः उपपादयन्ति तत्तादृशानां कृते स्पष्टम् उपपादयति। अत्र उपदिश्यमानः भक्तियोगः एव। योऽयं भक्तियोगः
ज्ञानयोगकर्मयोगाभ्याम् अनुगृहीतः। अतः अत्र भक्तियोगस्य भूमत्वम् आधिक्यं यथा भूमविद्यायाम् आत्मतत्त्वज्ञानस्य परमात्मतत्त्वज्ञानस्य आधिक्यं स्वात्मतत्त्वज्ञानं प्रकृतितत्त्वज्ञानं प्रपञ्चज्ञानम् इत्याकारकं निखिलमपि यद्यपि अपेक्षितं परन्तु तत्सर्वं प्रधानं न। एतत् सर्वं तज्ज्ञानाय कल्पते। अतः स्वात्मतत्त्वज्ञान अचित्तत्वज्ञानाभ्याम् अनुगृहीत आत्मतत्त्वज्ञानम् अत्यन्तं प्रधानं मुख्यं भूमा। अतः तद्वत् अत्रापि एतत् अस्माभिः ग्राह्यं भक्तियोगस्य प्राधान्यं स्पष्टरूपेण स्थूणालिखनन्यायेन अधिगन्तव्यम् इत्यर्थः। पश्यन्तु, भूमविद्यायामिव आत्मानुभवोक्तिः अपि ऐश्वर्योक्तिवत् भगवदनुभवापेक्षया निकृष्टपुरुषार्थत्वज्ञापनाय। तस्य पुरुषार्थत्वं नास्ति इति न, परन्तु तत् निकृष्टं कस्य सन्निधौ? आत्मतत्त्वज्ञानसन्निधौ अन्यत् सर्वमपि ऐश्वर्यतत्त्वज्ञानादिकं निकृष्टम् इत्येवं रूपेण यथा ज्ञायते तथा अत्रापि भक्तियोगस्य परमपुरुषार्थलक्षणमोक्षसाधनत्वं यश्च भक्तियोगः ज्ञानकर्मानुगृहीतः इति तयोः अपि मोक्षसाधनत्वं नास्ति इति न। ज्ञानयोगकर्मयोगयोः अस्ति, परन्तु यावन्मोक्षसाधनत्वं भक्तियोगस्य भवति तावन्न। प्रत्युत भक्तियोगसहकारित्वेन रूपेण भक्तियोगोत्पत्तौ सहकारित्वेन रूपेण अनयोः द्वयोः अपि साधनत्वम् इत्यभिप्रायः। तत्तु स्पष्टरूपेण उपपादितमित्यर्थः। मोक्षसाधनतया इति साध्यसाधनभावनिर्देशेन संसारी आत्मनः एव नित्यमुक्तिः वदन्तोः निराकृताः मोक्षसाधनतया परमपुरुषार्थमोक्षसाधनतया भक्तियोगः। अतः भक्तियोगः साधनं, साध्यः मोक्षः। संसार्यात्मनः एव नित्यमुक्तिः इत्येवं रूपेण ये परं वदन्ति ते अनेन निराकृताः दूरीकृताः भवन्ति। कुतः? साध्यसाधनभावः स्पष्टरूपेण उपपादितः। ज्ञानकर्मानुगृहीतभक्तियोगः साधनम्, एवञ्च साध्यः मोक्षः, यः परमपुरुषार्थलक्षणः मोक्षः। मोक्षसाधनतया वेदान्तोदितं वेदान्त उदितं विहितम् इत्यर्थः, न तु वेदान्तोत्पादितम् इत्यर्थः। वेदान्ते साधनत्वेन रूपेण विधानं कृतं, तस्मात् कथमपि उत्पादितम् इत्येवं रूपेण नावगन्तव्यम् इत्यभिप्रायः। एतेन अविधेयज्ञानवादिनो निरस्ताः। अतः वेदान्ते मोक्षस्य साधनरूपेण भक्तियोगः विहितः। अतः भक्तियोगः न विहितः इत्येवं रूपेण ये परम् उपपादयन्ति वेदान्ते शास्त्रे, तत्तु ज्ञानमेव उक्तं, तत्तु कर्म एव उपपादितं, भक्तिः नोपपादिता इत्येवं रूपेण ये परम् उपपादयन्ति तेषां कृते अयं स्पष्टरूपेण प्रत्युत्तरं भवति। अनेन नाम भक्तियोगः अत्र विहितः इत्यर्थः इति। नाम विधानं वर्तते। विधानं ज्ञानस्यैव, ब्रह्मवेद ब्रह्मैव भवति इत्यादिरूपेण
वेदनस्य ज्ञानस्यैव विधानं वेद ब्रह्मवेद इत्यनेन भक्तियोगस्यैव विधानम् इत्येवं रूपेण वयं वदामः। ते तु ज्ञानस्यैव विधानम् इत्येवं रूपेण उपपादयन्ति, न तत्र मोक्षसाधनत्वेन रूपेण उपपादितत्वात् तत्र भक्तियोगस्यैव नाम ज्ञानस्यैव विधानं, परन्तु तज्ज्ञानं कीदृशम् इति चेत् निरन्तर अविच्छिन्न तैलधारावद् अविच्छिन्न स्मृतिसन्ततिरूपं ज्ञानं, सा तु भक्तिः एव। अतः भक्तिरूपज्ञानमेव तत्र विधीयते इत्येवं रूपेण योऽयं सिद्धान्तः वर्तते, सः अनेन स्फुटो भवति इत्यभिप्रायः। अतः अविधेयत्वं वर्तते भक्तेः, भक्त्याः भक्तिरूपस्य साधनस्य इत्येवं रूपेण उपपाद्यमानाः अनेन तिरस्कृताः निरस्ताः दूरीकृताः भवन्ति। वेदान्तोदितस्य अर्थस्य उपबृंहणमत्र क्रियते इति भावः। अत्र गीतायाम् इतिहासपुराणाभ्यां वेदं समुपबृंहयेदित्युक्तत्वात् तत्र यत् विहितं वर्तते भक्तिः साधनरूपेण, तस्य भक्तिरूपापन्नस्य ज्ञानस्यैव अत्र उपबृंहणं क्रियते। कुत्र? गीताशास्त्रे। अतः अत्र भक्तियोगः उपबृंहितः, अतः वेदान्तोदितस्यैव अत्र उपबृंहणम् इत्यभिप्रायः इति। स्वविषयं तत्र वेदान्तोदितः भक्तियोगः यो वर्तते तत्र विषयः कः? ज्ञानं तु निर्विषयं न भवति। जानाति इति चेत् किं जानाति इति प्रश्नो भवति। अत्र भक्तियोगः ज्ञानरूपः, अविच्छिन्नस्मृतिसन्ततिधारा किं विषयिका चेत् स्वविषयिका इति परमपुरुषः भक्ति। स्वविषयं भक्तियोगम् अवतारयामास, नाम परमपुरुषार्थभूतपरमपुरुषः यो वर्तते तद्विषयकं तैलधारावदविच्छिन्नस्मृतिसन्ततिरूपं ज्ञानं यच्च ज्ञानं ज्ञानकर्मानुगृहीतम् इत्यभिप्रायः इति। अतः स्पष्टयति स्वविषयं मोक्षार्थोपासनवाक्यानाम् अनन्यपरतया साक्षात् परमपुरुष आराधनविषयत्वमेव। स्वविषयं मोक्ष भक्तियोगम् अवतारयामास। स्वयमेव विषयभूतः भक्तियोगे। कोऽयं भक्तियोगः? वेदान्तोदितः भक्तियोगः। अतः वेदान्तेऽपि योऽयं भक्तियोगः विधीयते तत्रापि विषयभूतः अयमेव। कः? परमपुरुषः एव। अतः उपासने को विषयः इति चेत् परमपुरुषः एव। एवञ्च शास्त्रे वेदे उपासनमेव विधीयते मुख्यरूपेण। किं विषयकम् उपासनं? परमपुरुषविषयकम् उपासनम्। उपासनं नाम भक्तियोगः, ज्ञानम्। अतः परमपुरुषविषयक उपासनं यत् तत्र विधीयते तत्र सर्वत्रापि विषयभूतः परमपुरुषः एव। परन्तु बहुत्र कर्म विधीयते खलु, अन्यत्र बहुत्र केवलं ज्ञानं विधीयते खलु इत्येवं रूपेण भाति चेत् कर्मादिकमपि निखिलं परमपुरुष आराधनरूपमेव। यच्च ज्ञानादिकं तत्र उपपाद्यते सद्विद्या दहरविद्या अन्यान्यविद्या इति तत्र सर्वत्रापि विषयरूपेण विद्यमानः परमपुरुषः एव। अतः स्वविषयमेव वेदान्तोदितमपि तत्रापि कर्मादिकं न, कर्म आराध्यस्य तस्य परमपुरुषस्यैव उपपादनम्। अतः मोक्षार्थ उपासनवाक्यं निखिलमपि अनन्यपरतया साक्षात् परमपुरुष आराधनविषयत्वमेव। यत्र कर्मादिकमपि विधीयते नित्यनैमित्तिकप्रायश्चित्तादिकं तत्रापि सर्वत्रापि साक्षात् परमपुरुषविषयक आराधनमेव इत्यभिप्रायः। अथर्वशीलः प्रतर्दनविद्यादिषु
रुद्रेन्द्रादिभिः स्वस्य मुमुक्षूपास्यत्ववचनेऽपि रुद्रेन्द्याद्यन्तर्यामिभूतः परमात्मैवोपास्य इति शास्त्रदृष्ट्या तु उपदेशो वामदेववत् इति सूत्रकारैरेव प्रतिपादितमिति भावः। अस्तु, बहुत्र रुद्रेन्द्रादीनाञ्च उपपादनं भवति, तेषामपि उपास्यत्वेन रूपेण उपपादनं भवति खलु इति चेत् तत्कृते अस्माभिः वेदार्थसङ्ग्रहादिषु सर्वत्रापि प्रत्युत्तरं प्रदत्तमेव इति चिन्तयन्ति खलु आचार्याः। अतः स्पष्टयन्ति अत्र रुद्रेन्द्रादिरूपेण तत्र मुमुक्षु उपास्यत्वेन रूपेण उपपादनं दृश्यते। न तत्र रुद्रो उपास्यः, न तत्र चतुर्मुखः प्रजापतिः उपास्यः, अपि तु तदन्तर्यामी परमपुरुष एव उपास्यः। अतः सर्वत्रापि रुद्रेन्द्रादिशब्दैः शास्त्रदृष्ट्या उपदेशः साक्षात् रुद्र ब्रह्मादि अन्तर्यामी परमपुरुषः एव विधीयमानो भवति। तत्तु शास्त्रदृष्ट्यादुपदेशो वामदेववत् इति वामदेवस्य दृष्टान्तमपि उपादाय अहम् अनुरभवं सूर्यश्च इत्येवं रूपेण तदीयं यत् उपासनदृष्टान्तं वर्तते तत्सर्वमपि उपादाय तत्र उपपादितमेव। अतः सूत्रकारैरपि प्रतिपादितं तदाधारेण अत्रापि अस्माभिः परमात्मा एव उपास्यत्वेन रूपेण उपपाद्यमानः। यद्यपि विधीयते कर्म, परन्तु कर्मणि आराध्यरूपेण मुख्यरूपेण उपास्यरूपेण उपदिश्यमानः एषः परमपुरुषः एव, न तत्र कर्म विषयो भवति। विषयस्तु परमपुरुषः एव। अतः उपासनविधानमेव इत्यभिप्रायः। अतः भक्तियोगः एव तत्रापि। ये तेन वेदोन्वेदान्तोदितस्वमाहात्म्यवादिनो भगवतः स्वगुणाविष्क्रियादोषो नात्र भूतार्थशंसिनः इति सूचितम्। वेदान्त उदित स्वमाहात्म्यवादिनः वेदान्ते यत्र क्वापि किमपि उपपादितं भवति तत्सर्वमपि तदीयमेव उपपादनं, तदुपपादनमेव तस्यैव माहात्म्यं तत्र विधीयते। तन्माहात्म्यज्ञानेन तद्विषयकज्ञानं प्रपञ्चितं भवति, अवगतं भवति, स्फुटं भवति। तेन एतस्य कृते उपासनमपि अनितरसाधारणं भवितुमर्हति। अतः स्वगुणाविष्क्रियादोषो नात्र भूतार्थशंसिनः। स्वस्य अन्यस्य वा गुणादिकं तत्र उपपाद्यते इति चेत् तस्य माहात्म्यमेव उच्यते इत्यर्थः। अत्र दोषो नास्ति, तस्य उपपादनं नास्ति, तद्गुण उपपादनमेव। अतः अहं जीवः अपि तद्गुणः एव, एषा विस्तृता प्रकृतिः अपि तद्गुणः एव। अतः यथा परमपुरुषस्य सौन्दर्य सौशील्य वात्सल्यादिकं गुणरूपेण भवति, तथा सम्पूर्णः प्रपञ्चः चिदचित् शरीररूपेण विद्यमान परमपुरुषस्य शरीररूपेण गुणरूपेण गौणरूपेण तदीय गुणगण उपपादनरूपेण इव भवति। गुणगण उपपादनेन तस्यैव माहात्म्यम् अभिहितं भवति। अतः गुण उपपादनेन अत्र दोषः नास्ति, नात्र दोषः। नात्र भूतार्थशंसिनः इति तत्रापि सूचितमेव।
अतः स्वविषयमेव सर्वत्रापि उपपाद्यमानम् इत्यर्थः। अतः भक्तियोगे विषयः कः इति चेत् स्वयमेव विषयः। उपासनमेव तत्र अवतारयामास। उपासनस्य विषयः स्वयं श्रीकृष्णः परमपुरुषः एव। स्वविषयं भक्तियोगम् अवता ज्ञानकर्मानुगृहीतम् अवतारयामास। प्रधानविधेयांशनिष्कर्षाय भक्तियोगमित्युक्तम्। प्रधाननिष्कर्षांशविषयः कः इति चेत् सः साक्षात् स्वविषयमित्युक्तं खलु। श्रीकृष्णः श्रीकृष्णम् अवतारयामास इत्येवं रूपेणैव स्यात्। यत् भक्तियोगः नाम उपासनम् अत्र विधीयते, तत्र विषयः परमपुरुषः इति अस्मत्कृते स्फुटरूपेण अवगतः भवेत्। अतः प्रधानविधेयांशनिष्कर्षाय विधेयः कः? परमपुरुषः एव। कुत्र? उपासने इत्यर्थः। इति भक्तियोगम् इत्युक्तं। ज्ञानकर्मानुगृहीतं ज्ञानकर्मसाध्यत्वम् इत्यर्थः। ज्ञानकर्म अनुगृहीतम् इत्युक्तं खलु। किं तत् इत्युक्ते ज्ञानेन ज्ञानयोगेन कर्मणा कर्मयोगेन च अनुगृह्यमाणः अयं भक्तियोगः इति चेत् साध्यः अयं भक्तियोगः। अतः नित्यनैमित्तिकप्रायश्चित्तादिकं निखिलमपि वेदान्तोदितं कर्म भक्तियोगसाधनरूपमेव भवति। यत् स्पष्टयन्ति ज्ञानकर्मसाध्यत्वं क्रियाकलापः सम्पूर्णः अपि अस्मत्कृते परमपुरुषविषयक उपासनस्य कृते पूर्णरूपेण उपकरोति। यतोहि क्रियाकलापादिकं निखिलमपि परमपुरुषस्य आराधनरूपम्। नित्यनैमित्तिकप्रायश्चित्तादिकं निखिलमपि परमपुरुष आराधनरूपम्। अतः इंद्रादीन् उद्दिश्य आहुत्यादिकम् अग्न्यादीन् उद्दिश्य आहुत्यादिकं दीयते यत्र कर्मणि तत्रापि मुख्यरूपेण उपास्यः सः परमपुरुषः एव। तदङ्गोपासनेन अङ्गिनः एव उपासनं भवति। तद्गुण उपासनेन अनुसन्धानेन तद्गुणविशिष्टस्य परमपुरुषस्यैव उपासनं भवति, अनुसन्धानं भवति, ध्यानं भवति, आराधनं भवति इत्यर्थः। अतः ज्ञानकर्मानुगृहीतं नाम ज्ञानकर्मसाध्यत्वं एतेन समुच्चयादिपक्षाः निरस्ताः। ज्ञानयोगः, कर्मयोगः, भक्तियोगश्च परमपुरुषस्य प्राप्तौ मोक्षस्य प्राप्तौ साधनम् इत्येवं रूपेण ये परं चकारेण त्रयाणामपि समुच्चयं कृत्वा वदन्ति, ये परं केचन पृथक् पृथगपि साधनम् उपपादयन्ति, ते सर्वेपि निरस्ताः। नाम केवलं केचन वदन्ति खलु अहं कर्मयोगी, साक्षात् कर्मादिकमेव अनुतिष्ठामि, अतः मदीयकर्मणा एव मत्कृते मोक्षो भवति इति पृथग्रूपेण कर्मणः एव मोक्षसाधनत्वं चिन्तयन्ति। तत् सर्वथा निरस्तम्। ये परं केचन ज्ञानेनैव मोक्षसाधनं भवति इति वदन्ति, तदपि निरस्तम्। यावत्पर्यन्तं भक्तियोगः न भवति, परमपुरुषविषयकनिरन्तर अनुध्यानम् इत्याकारकं न साधितं भवति, न प्रकल्पितं भवति, न अनुसन्धितं भवति, न अनुभूतं भवति, तावत्पर्यन्तं मोक्षः शक्य एव न। तत् कथं भवति इति चेत् ज्ञानकर्म अनुग्रहेण भवति। अतः एतयोः द्वयोः अथवा एतेषां त्रयाणां ये परं समुच्चयेन साधनत्वं वदन्ति, ये परं पृथक् पृथक् रूपेण साधनत्वं वदन्ति, ते सर्वे अपि निरस्ताः। समुच्चयेनापि साधनत्वं नास्ति। एवञ्च त्रयमपि अस्ति,
परन्तु ज्ञानयोगः कर्मयोगः भक्तियोगश्च साधनम् इति समुच्चयं कुर्वन्ति खलु तेनापि एते पूर्वाचार्याः वेदान्तोदितत्वं न अङ्गीकुर्वन्ति वेदान्ते तु स्फुटरूपेण एतयोः द्वयोः एते साधनत्वमेव भक्तियोगस्य उपपादितं करणत्वं भक्तियोगे एव भवति इति वा साध्यत्वं मुख्यत्वं साक्षात् साधनं किमिति चेत् भक्तियोगः स च भक्तियोगः एताभ्यां द्वाभ्याम् अनुगृहीतः अतः ज्ञानकर्म अनुगृहीतम् इति चेत् ज्ञानकर्मसाध्यः भक्तियोगः अनेन समुच्चयपक्षः पृथक् साधनत्वपक्षः एषः सर्वोऽपि पूर्णरूपेण निरस्तः अन्ये केचन तु ज्ञानस्य कृते भक्तियोगः साधनम् ज्ञानस्य कृते कर्मयोगः साधनम् इत्येवं रूपेण उपपादयन्ति सोऽपि निरस्तः अतः इत्यादि पक्षाः केचन वदन्ति ज्ञानकर्मयोगः एव मुख्यः कर्मयोगस्य कृते ज्ञानयोगः अपि साधनं भवति भक्तियोगः अपि साधनं भवति निरन्तर अनुसन्धानं कुर्वन्नेव खलु परमपुरुषविषयकचिन्तनं कर्तुं शक्नोति अतः भक्तियोगः अपि ज्ञानयोगस्य कृते अथवा भक्तियोगः अपि कर्मयोगस्य कृते साधनम् इत्येवं रूपेण उपपादयन्तः ये परं पठन्ति तेषां सर्वेषामपि पक्षाः अनेन ज्ञानकर्म अनुगृहीतः भक्तियोगः तत् स्वविषयकं परमपुरुषः श्रीकृष्णः अवतारयामास इति कथनेन एतत् सर्वमपि स्फुटं भवति इत्यभिप्रायः वैराग्यस्य संग्रहश्लोके पृथगुक्तस्यापि निष्ठाद्वयानुप्रविष्टत्वादिह अनुक्तिः वैराग्यम् अपेक्षितं खलु तत्र उपपादितं खलु आदावेव स्वधर्मज्ञानवैराग्यसाध्यभक्त्येकगोचरः इत्युक्तम् अतः ज्ञानकर्म अनुगृहीतः भक्तियोगः इति चेत् ज्ञानकर्माभ्यामेव भक्तियोगः प्राप्तो भवति वैराग्यस्य अपेक्षा नास्ति वा तर्हि योऽयं यच्च वैराग्यं साधनरूपेण भवति इत्येवं रूपेण सङ्ग्रहश्लोके यामुनाचार्यैः भणितम् अतः यामुनाचार्योक्त विरुद्धरूपेणैव येभिः आचार्यैः उपपादितमिति स्यात् खलु ज्ञानकर्म अनुगृहीतं भक्तियोगः अनुगृहीतः भक्तियोगः इत्युच्यते चेत् तत्र वैराग्यमपि योजनीयं खलु इति कदाचित् संशयः स्यात् अतः वदन्ति पृथगुक्तस्यापि निष्ठाद्वय अनुप्रविष्टत्वात् ज्ञाननिष्ठा कर्मनिष्ठा इति या वर्तते कर्मनिष्ठा कर्मयोगः चेत् कर्मनिष्ठा ज्ञानयोगः चेत् ज्ञाननिष्ठा ज्ञाने निश्शेषेण स्थितिः गीतार्थ किमस्ति नहीं रक्ष गीतार्थ तात्पर्यचन्द्रिकायाः आदौ एव तात्पर्यचन्द्रिकायामेव गीतार्थसङ्ग्रहस्य आदौ एव नहीं गीतार्थसङ्ग्रहस्य आदावेव ज्ञाननिष्ठा कर्मनिष्ठा इत्येवं रूपेणैव ज्ञानकर्म अनुगृहीतम् इत्येवं रूपेण उक्तं तत्र स्वधर्मज्ञानवैराग्य धर्मशब्देन कर्म उच्यते ज्ञानशब्देन ज्ञानम् उच्यते धर्मनिष्ठा उच्यते कर्मनिष्ठा धर्मनिष्ठा नाम कर्मनिष्ठा ज्ञानं चेत् ज्ञानयोगः नाम ज्ञाननिष्ठा इत्युच्यते इत्युक्तं खलु एताभ्यां द्वाभ्यामेव वैराग्यमपि आगतं वैराग्यं नास्ति चेत् कर्मणि निष्ठा कथमायाति वैराग्यं नास्ति चेत् ज्ञाने निष्ठा कथमायाति अतः वेदान्त अध्ययने एव प्रवृत्तो न भवति वेदान्ते निश्शेषेण स्थितिः न भवति चेत् वेदान्ते निश्शेषेण स्थितिः तदानीमेव भवति वेदान्तेतरविषयेभ्यः एतस्य कृते वैराग्यम् आगच्छेदेव अतः परमपुरुषविषयक निष्ठा इति चेत् तदानीं ज्ञानयोगेऽपि निष्ठा भवेत् कर्मयोगेऽपि निष्ठा भवेत् सा निष्ठा च वैराग्यसम्पन्ना एव भवति वैराग्यादेव सोत्पन्ना भवति अतः तत्रैव प्रविष्टम् इत्यर्थः
निष्ठाद्वय अनुप्रविष्टत्वात् वैराग्यस्य अत्र न उक्तिः अतः स्वधर्मज्ञान वैराग्य साध्यभक्त्येकगोचरः इत्येवं रूपेण यामुनार्याणाम् उक्तिर्या वर्तते तदुक्त्यविरुद्धा एव एतेषां भाष्यपङ्क्तिः। एवम् उपायोपेयात्मकम् उभयमपि शास्त्रप्रतिपाद्यमिति संग्रहश्लोकतात्पर्यमुक्तं भवति। अतः शास्त्रं किं वदति चेत् उपायमपि वदति उपेयमपि वदति। उपेयः सः परमपुरुषः, उपेयस्यापि उपपादनं करोति, उपायस्य योऽयम् उपायः तदपि उपपादयति। कोऽयम् उपायः? भक्तियोगः। भक्तियोगस्य कृते कः उपायः? यतोहि भक्तियोगः उपेयो भवति, तदानीं तस्य कृते उपायः ज्ञानयोगः एवञ्च कर्मयोगः, नाम ज्ञाननिष्ठा एवञ्च कर्मनिष्ठा। ज्ञाननिष्ठा कर्मनिष्ठा च विना वैराग्यं न भवति। अतः वैराग्यमपि तत्र प्रविष्टमेव भवति, उपपादितमेव भवति इत्यभिप्रायः। भक्तियोगः साक्षादुपकारकः, ज्ञानकर्मकः आरादुपकारकः इति वक्तुं शक्यते। तद्वारा उपपादकः इत्यर्थः। साधनम् इत्येव अभिप्रायः। उपकारकम् इत्यपेक्षया तु किं भवति, मुख्यं साधनम् इति स्यात् इति न स्यात्। अतः उपकारकम् इत्यपेक्षया प्रयोजकं साक्षात् साधनम् इत्येव उपपादनीयम्। अतः सङ्ग्रहश्लोकतात्पर्यमुक्तम् इति भावः। मोक्षसाधनतया वेदान्तोदितं भक्तियोगमिति वचनात्, मोक्षसाधनतया वेदान्तोदितं भक्तियोगम् इत्युक्तं खलु। अतः उपासनस्य अर्वाचीनब्रह्मप्राप्त्यादिसाधनत्वं वाक्यार्थज्ञानमात्रस्य मोक्षसाधनत्वं च वदन्तः प्रत्युक्तः। अतः उपासनस्य अर्वाचीनब्रह्मप्राप्तिसाधनत्वम्, उपासनमेव ब्रह्मसाधनं, नाम भक्तियोगः एव परमपुरुषप्राप्तौ साधनं भवति। वाक्यार्थज्ञानान् मोक्षः इत्येवं रूपेण वदन्ति खलु, स च पक्षः निरस्तो भवति। कुतः? वेदान्तोदितं भक्तियोगम् अवतारयामास इत्युक्तं। भक्तियोगः एव साधनम्, एवञ्च उपासनमेव साधनं। कुत्र? ब्रह्मप्राप्तौ। अतः तदपि अर्वाचीनं साधनमपि तदेव। तद्विना कथमपि ब्रह्मप्राप्तिः न भवति। अतः वाक्यार्थज्ञानात् मोक्षः इति वदन्ति खलु, ज्ञानान् मोक्षः इति। तत्त्वमसि अहं ब्रह्मास्मि इत्यादि वाक्यार्थज्ञानान् मोक्षः इत्येवं रूपेण ये परमुपपादयन्ति अद्वैतिनः, तेषामपि पक्षः अनेनैव निरस्तो भवति इत्यभिप्रायः। वाक्यार्थज्ञानमात्रस्य मोक्षसाधनत्वं वदन्तः प्रत्युक्ताः, तिरस्कृताः। ज्ञानसाध्य ज्ञानध्यानादिसामान्यवचसां भक्तिरूपविशेषे पर्यवसानमिति तत्तु उक्तं। ज्ञानं साधनं, ज्ञानं भक्तिः इत्यादिकं निखिलमपि समानवाचकशब्दः। उपासनमेव वदति इत्यर्थः। अतः ब्रह्मवेद ब्रह्मैव भवति इति चेत्, ब्रह्मवेद इति चेत् ब्रह्मविषयकभक्तियोगं यः करोति सः इत्यर्थः। ब्रह्म जानाति इति चेत् ब्रह्म उपासनं करोति इत्येव अभिप्रायः। अतः ज्ञानशब्दः, भक्तिशब्दः, सर्वोपि उपासनशब्दः समानवाचकः इत्येवं रूपेण तु अनेनैव पर्यवसितं भवति इत्यभिप्रायः। एतच्च अखिलम् उत्तरत्र एतत् कथं ज्ञायते? उपासनं भक्तियोगः ज्ञानं सर्वं समानमिति कथं ज्ञायते इति उत्तरत्र गम्यते इत्यभिप्रायः। इति उत्तरत्र व्यक्तं भविष्यति, स्फुटं भविष्यति इत्यभिप्रायः। तत्र पाण्डवानां कुरूणां च युद्धे प्रारब्धे स भगवान् पुरुषोत्तमः सर्वेश्वरेश्वरो जगदुपकृतिमर्त्यः आश्रितवात्सल्यविवशः पार्थं रथिनम् आत्मानं च सारथिं सर्वलोकसाक्षिकं चकार। एवं ज्ञात्वापि सर्वात्मनान्धो धृतराष्ट्रः सुयोधनविजयबुभुत्सया
ಸಂಜಯಂ ಪಪ್ರಚ್ಛ ಇದು ಅಗ್ರಿಮೇ ವರ್ಗೆ ಆಲೋಪಯಾಮಃ. ಇನ್ನು ಭಾಷ್ಯವನ್ನು ನೋಡಿ ವಾಶ್ಯಂ அப்புறம் அந்த ஸ்ரீயப்பதிகின்றது அங்கே நிறுத்தி பாராட்டும். ஸ்ரீமதே ராமானுஜாய நமஹ.